अथ कायार्पितस्थलम् शिवस्य पररूपस्य शिवस्य पररूपस्य सर्वानुग्राहिणोर्चने सर्वानुग्राहिणोर्चने त्यागो देहाभिम स्य त्यागो देहाभिमानस्य कायार्पितमुदाहृतम् कायार्पितमुदाहृतम् यदा योगि निजम् गेहम् यदा योगि निजम् देहम् शिवाय विनिवेदयेत् शिवा तदा भवति तद्रूपम् तदा भवति तद्रूपम् शिवरूपं न संशयः शिवरूपं न संशयः इन्द्रियप्रीति हेतूनि इन्द्रियप्रीतिहेतूनि विषया च विषया च सुखानि सुखचिद्रूपे सुखानि सुखचिद्रूपे शिवयोगी निवेदयेत् शिवयोगी निवेदयेत् दर्शनात् स्पर्शनाद् भुक्तेः दर्शनात् स्पर्शनाद् भुक्तेः श्रवणाद् घ्राणनादपि श्रवणाद् घ्राणनादपि विषयेभ्यो यदु उत्पन्नम् विषयेभ्यो यदुत्पन्नम् शिवे तत् सुखमर्पयेत् शिवे तत् सुखमर्पयेत् देहद्वारेण यद्यत्स्यात् देहद्वारेण यद्यत् स्यात् सुखम् प्रासङ्गमात्मनः सुखम् प्रासङ्गमात्मनः तत्तन्निवेदयन् शम्भोः तत्तन्निवेदयन् शम्भोः योगी भवति निर्मलः योगी भवति निर्मलः इति कायार्पितस्थलम्